శ్రీ గురుభ్యో నమః. శ్రీలక్ష్మీ రమణం నౌమి గౌరీ రమణరూపిణం స్ఫోటరూపం యతఃసర్వం జగదేతద్వివర్తతే. భూషణసారः. ఇదానీం స్ఫోటనిర్ణయः తత్ర తృతీయకక్ష్యా ప్రభా. న్యాయమూలభూతాः వైశేషికాः ఇత్థం శబ్దస్య అనిత్యత్వం సమర్థయంతి. అనిత్యత్వం తత్ర ముద్రణదోషः విద్యతే. వైశేషికాः कीदृशाः? न्यायमूलभूताः इत्युक्ते वैशेषिकानां किं मूलभूतं? न्यायशास्त्रमेव मूलभूतं. ते किं वदन्ति वैशेषिकाः? शब्दस्य अनित्यत्वं ते अपि समर्थयन्ति. कथम्? इत्थं तथा हि कर्माप्याशु विनश्यति शब्दोप्याशु विनश्यति सोऽयं गुणस्य सतः अपवर्गः आशु विनाशः. स खलु कर्मभिः साधर्म्यम्. अनित्यस्य कर्मणः साधर्म्यात् शब्दोप्यनित्यः इति भावः. ते किं वदन्ति? कर्म अपि आशु विनश्यति. कर्म इत्युक्ते व्यापारः. कर्मकारकं नास्ति, व्यापारः, क्रिया. तत् कथमस्ति? आशु विनश्यति. सत्यम्. आशुतरविनाशित्वं क्रियायाः. क्रिया आशुतरविनाशिनी. व्यापारः क्षणिकः. शब्दोऽपि आशु विनश्यति. शब्दः अपि कथम् अस्ति? आशु विनश्यति. ध्वनिः. शब्दः इति अत्र सर्वत्र ध्वनिमेव आधारीकृत्य वदन्ति. सोऽयं गुणस्य सतः अपवर्गः. सोऽयं विनाशः. कः विनाशः? कर्मणः विनाशः. तद्वत् शब्दस्यापि विनाशः इति इतः पूर्वम् उक्तं. सः विनाशः सतः विनाशः इत्युक्ते यः पदार्थः विद्यते विद्यमानस्य एव पदार्थस्य विनाशः भवति. तर्हि कर्मणः विनाशः इत्युक्ते कदाचित् कर्म विद्यते इति अङ्गीकर्तव्यं. विद्यमानस्य कर्मणः एव विनाशः. तद्वत् शब्दः विनश्यति इत्युक्ते विद्यमानस्य एव शब्दस्य विनाशः इति अङ्गीकर्तव्यं. स्मारयति. सोऽयम् इत्युक्ते सोऽयं विनाशः गुणस्य सतः अपवर्गः. सतः विद्यमानस्य एव अपवर्गः. अपवर्गः नाम आशुविनाशः. अपवर्गः नाम आशुविनाशः. सतः गुणस्य इत्युक्ते सत्त्वविशिष्टस्य सत्त्वरूपगुणविशिष्टस्य पदार्थस्य. सत्त्वम् इति एकः धर्मः. तादृशधर्मेण विशिष्टस्य एव पदार्थस्य किं भवति? विनाशः भवति. सोऽयं गुणस्य सतः अपवर्गः. अपवर्गः नाम आशुविनाशः. स खलु कर्मभिः साधर्म्यम् इत्युक्ते अयम् आशुविनाशः कर्मभिः साकं समः विद्यते. शब्दे किं विद्यते? आशुविनाशः विद्यते. कर्मणि किं विद्यते? आशुविनाशः विद्यते. विनाशः इत्युक्ते क्लेशः नास्ति रा. शब्दः आशुविनाशी. विनाशः इत्युक्ते तत्र नाशव्यापारः एव. एवञ्च कर्मणि आशुविनाशः विद्यते. शब्दे अपि आशुविनाशः विद्यते. एवञ्च कर्मणः शब्दस्य च उभयोः मध्ये किं साधर्म्यम्? आशुविनाशित्वं साधर्म्यम् इति वक्तव्यं. स खलु कर्मभिः साधर्म्यं. स खलु आशुविनाशः कर्मभिः साकं कस्य साधर्म्यं? शब्दस्य साधर्म्यम् उक्तम्. अनित्यस्य कर्मणः साधर्म्यात् शब्दोऽपि अनित्यः इति भावः. तर्हि कर्म नश्यति
कर्मणि नाशः विद्यते इत्युक्ते कर्म अनित्यम् इति ज्ञायते। तर्हि कर्मणा साकं यदि शब्दः सधर्म तत्र समानधर्मः तर्हि शब्दः अपि अनित्यः। अनित्यस्य कर्मणः साधर्म्यात् शब्दोऽपि अनित्यः इति भावः। एतत् सर्वं सूत्रानुरोधेन इतः परं वदति। तथा च सूत्रं किं सूत्रं? वैशेषिकसूत्रं गुणस्य सतः अपवर्गः कर्मभिः साधर्म्यम्। अवगतं वा? गुणस्य सतः अपवर्गः कर्मभिः साधर्म्यम्। इदानीं सतः इत्युक्ते सत्त्वविशिष्टस्य इत्युक्ते विद्यमानस्य इत्यर्थः। अपवर्गः नाम आशुविनाशः कर्मभिः साधर्म्यम्। अवगतं वा? कर्मभिः साधर्म्यम् इति। इदानीं तस्य व्याख्यां करोति। सतः नित्यस्य, सतः इत्यस्य नित्यस्य, सत्त्वविशिष्टपदार्थः कीदृशः? नित्यः। सत्त्वविशिष्टपदार्थः तावत् तमंशमादाय सत्त्वांशमादाय तस्मिन् क्षणे वस्तुतः नित्यस्य इति विद्यते। वक्तव्यं विद्यमानत्व यस्मिन् क्षणे अहं वदामि, किञ्चित् उपरि किं वदति इति न जाने। इदानीं तावत् तस्मिन् क्षणे सः पदार्थः विद्यते इति कृत्वा नित्यत्वं प्रायः वक्तव्यं। सतः नित्यस्य शब्दस्य लिङ्गाभावात्, शब्दस्य इति कमा तत्र स्यात्, लिङ्गाभावात् इत्युक्ते शब्दनित्यत्वसाधकप्रमाणाभावात् अनित्यत्वम्। तादृशं लिङ्गम्। एवञ्च नित्यस्य शब्दस्य प्रमाणाभावात् अनित्यत्वम् इति अन्वयः। तर्हि किं भोः, नित्यस्य शब्दस्य इत्युक्ते शब्दः नित्यः इति त्वमेव वदसि। प्रमाणाभावात् अनित्यत्वम् इत्युक्ते शब्दः अनित्यः इति त्वमेव वदसि। तर्हि कथं परस्परविरोधः इति प्रश्नः भवेत्। तत्र अस्माभिः एवं वक्तव्यं, नित्यत्वेन अन्यैः यः शब्दः अङ्गीक्रियते वस्तुतः सः शब्दः नित्यः नास्ति प्रमाणाभावात्। अवगतं वा? इति एवं वक्तव्यम्। अथवा इतः पूर्वं मया उक्तप्रकारेण तस्मिन् क्षणे विद्यते इति कृत्वा नित्यत्वं, परन्तु नित्यत्वस्य तत् लक्षणं नास्ति। तत्र किं कालत्रय अबाध्यत्वं, किं कालत्रय अबाध्यत्वं, किं त्रैकालिक अबाध्यत्वम् इति विद्यते। त्रिषु अपि कालेषु यः पदार्थः न बाध्यते सः पदार्थः नित्यः, त्रैकालिक अबाध्यत्वम् इति विद्यते। एवञ्च इदानीमेवं वक्तव्यं, किं वदति? नित्यस्य शब्दस्य लिङ्गाभावात्। किं लिङ्गं नास्ति? शब्दः नित्यः इति साधयितुं किमपि लिङ्गं नाम प्रमाणं नास्ति। शब्दनित्यत्वसाधकप्रमाणाभावात् अनित्यत्वम्। अवगतं? तदनन्तरं यदा तु असौ नोपलभ्यते तदा एतस्य सत्त्वे न किञ्चित् प्रमाणमस्ति। सः वदति, पश्यतु लोके एवं विद्यते। तत्र इदानीं तावत् अस्माकं गृहे घटः, ह्यः अस्माकं गृहे घटः आसीत्, इदानीम् अस्माकं गृहे घटः न उपलभ्यते। तर्हि भूतकाले घटः आसीत्, वर्तमानकाले घटः नास्ति, अतः घटः इति पदार्थः अनित्यः इति वक्तुं शक्यते वा इति पृष्टे तथा न। यद्यपि घटः भूतकाले अस्माकं गृहे आसीत्, इदानीम् अस्माकं गृहे नास्ति, तथापि इदानीं पारिपार्श्विकगृहे सः घटः स्यात्। एवञ्च यद्यपि अस्मिन् देशे न उपलभ्यते, अस्मिन् देशे अस्मिन् काले न उपलभ्यते, तथापि अन्यस्मिन् देशे अस्मिन् काले उपलभ्यते एव। तर्हि नित्यः पदार्थः नाम कः इत्युक्ते देशम् आधारीकृत्य अस्मिन् देशे नोपलभ्यते इति कारणात् शब्दः अनित्यः, अस्मिन् देशे उपलभ्यते इति कारणात् तथा न। नित्यत्वं नाम त्रिषु अपि कालेषु इत्युक्ते अस्मिन् अपि समये
कुत्रापि देशे नोपलभ्यते इति उक्ते एव अनित्यत्वम् अस्मिन् देशे अत्र न उपलभ्यते अन्यत्र उपलभ्यते इत्युक्ते अनित्यत्वं नास्ति एवमस्ति वा एवञ्च अयं वदति पश्यतु यदा तु असौ नोपलभ्यते असौ शब्दः तावत् इदानीं नोपलभ्यते शब्दः नाम ध्वनिः अत्र सर्वत्र ध्वनिः नोपलभ्यते इति कारणात् शब्दः अनित्यः इति यदि कश्चन वदति तस्य प्रतिवादः कथम् इत्युक्ते ननु इदानीं तव देशे नोपलभ्यते इति न अन्यत्र उपलभ्येत किल इति सः वदेत् अन्यः तस्मै प्रति अयं पृच्छति भवतु कुत्र उपलभ्यते इति वदतु भवान् अवगतं वा इदानीं घटः इत्युक्ते अस्माकं देशे अस्माकं गृहे अस्मिन् काले नोपलभ्यते तथापि अस्मिन्नेव काले अन्यस्मिन् देशे उपलभ्यते किल तद्वत् शब्दः अन्यत्र उपलभ्यते इत्यत्र किं नास्ति प्रमाणं नास्ति इति वदति यदा तु असौ नोपलभ्यते यदा इत्युक्ते कालः यस्मिन् काले असौ नोपलभ्यते तदा एतस्य सत्त्वे शब्दस्य सत्त्वे किञ्चित् प्रमाणं न किञ्चित् प्रमाणम् अस्ति किञ्चिदपि प्रमाणं नास्ति इति वदति अतः तर्हि नित्यत्वे घटविषये तावत् घटनित्यत्वे प्रमाणम् अस्ति परन्तु एतद्विषये प्रमाणं नास्ति इति कारणात् अयम् अनित्यः इदानीं गच्छामः वयं ग्रन्थानुरोधेन गच्छामः यदा त्वसौ नोपलभ्यते तदैतस्य सत्त्वे न किञ्चित् प्रमाणमस्ति नित्यत्वे प्रमाणाभावात् अनुपलब्धिकाले नास्ति इति प्रतीयते इदानीम् अनुपलब्धिः इदानीम् अनुपलब्धिः इति एकं प्रमाणम् एवं वादः वद्यते घटः अस्ति इति कश्चन वदति घटः अस्ति इति कथं वदसि इति पृष्टे अहं मम चक्षुषा चक्षुर्भ्यां दृष्टवान् तत्र चक्षुः एव प्रमाणं विद्यते एवञ्च प्रत्यक्षं प्रमाणं विद्यते एकम् उदाहरणं द्वितीयम् अन्धः अस्ति सः तस्य चक्षुः कार्यं न करोति परन्तु सः हस्तेन तत्सर्वं स्पृष्ट्वा घटः अस्ति इति तत्र किं प्रमाणम् अनुमानं प्रमाणं तत्र स्पर्शेन आकारविशेषस्य ज्ञानं भवति एतादृश आकारविशिष्टः घटः इति तावत् अनुमानप्रमाणेन एव भवति एवञ्च तत्र अनुमानप्रमाणमस्ति तद्वत् उपमानप्रमाणं भवतु तद्वत् शब्दप्रमाणमस्तु एतत् सर्वम् इदानीं घटमहं न दृष्टवान् तत्र घटः अस्ति अन्यस्मिन् प्रकोष्ठे घटः अस्ति इति अन्यः कश्चन वदति एवञ्च शब्दद्वारा घटः अस्ति इति मम ज्ञानं भवति एतत् सर्वं प्रमाणं साधु मम पुरतः घटः नास्ति इति वदति किं तत्र पृच्छति मम पुरतः घट पश्यतु अयं प्रश्नः भवति इदानीं मम पुरतः घटं नास्ति इति कथं वदति सः प्रत्यक्षप्रमाणेन सः वदति प्रत्यक्षमेव प्रमाणं प्रत्यक्षप्रमाणं नाम किं चक्षुरिन्द्रियं तत्र सः पृच्छति तत्र घटः नास्ति इति चक्षुरिन्द्रियं कथं जानाति तव तावत् प्रत्यक्षविषये चाक्षुषप्रत्यक्षविषये किम् उक्तं तत्र इन्द्रिय अर्थसन्निकर्षेण ज्ञानं भवति इति उक्तम् इन्द्रियं प्रकृते चक्षुः अर्थः घटः तत्र इन्द्रियस्य अर्थेन साकं यदा सन्निकर्षः तदानीं घटज्ञानं भवति साधु घटः नास्ति इदानीं घटः यदि नास्ति तर्हि चक्षुरिन्द्रियस्य धरातलेन साकमेव सम्बन्धः तर्हि चक्षुरिन्द्रियं किं वक्तुं शक्नोति किं प्रतिपादयितुं शक्नोति धरातलम् अस्ति इति वक्तुं शक्नोति प्रतिपादयितुं शक्नोति समर्थयति घटः नास्ति इति चक्षुरिन्द्रियं कथं वा प्रतिपादयितुं शक्नोति நீ தரையை பார்த்தியே தவிர குடத்தை பார்க்காத குடத்தை நீ எப்படி சொல்ல முடியும் एवञ्च तत्र प्रमाणं किम् अभावविषयकज्ञाने प्रमाणं किं वा भवितुमर्हति इति पृष्टे
तदानीम् एते मीमांसकादयः अनुपलब्धिः इति एकं प्रमाणं स्वीक्रियताम्। तत्र पुरतः घटः नास्ति इति तावत् कथं जानाति इत्युक्ते प्रथमं चक्षुरिन्द्रियस्य धरातलेन साकं सम्बन्धः। इदानीं प्रश्नः कः? घटः अस्ति वा न वा इति दृष्ट्वा वदतु इति प्रश्नः। घटः अस्ति वा न वा इति दृष्ट्वा वदतु इति प्रश्नः। अयं स्वचक्षुर्भ्यां पुरतः एवमेव प्रश्नः भवतु, पुरतः घटः अस्ति वा न वा इति दृष्ट्वा वदतु। अयं तावत् पुरतः पश्यति। पुरतः तस्य चक्षुषोः पुरतः विद्यमानप्रदेशेन साकं सम्बन्धः जातः। धरातलमस्ति इति ज्ञानं जातं। किं ज्ञानं न जातं? घटः अस्ति इति ज्ञानं न जातम्। एवञ्च कीदृशज्ञानं जातम् इत्युक्ते घटस्य अनुपलब्धिज्ञानं। अतः अनुपलब्धिः एव प्रमाणं कुत्र इत्युक्ते घटाभावः इति ज्ञानं विद्यते किल, तज्ज्ञानं प्रति अनुपलब्धिः नाम किं? यदि घटः स्यात् तर्हि मया ज्ञातः स्यात्, मया न ज्ञातः इति कारणात् मया न ज्ञातः इति अयमेव अंशः किमित्युच्यते? अनुपलब्धिः इत्युच्यते। मया अज्ञातः इति कारणात् घटः नास्ति। यदि स्यात् तर्हि मया ज्ञातः स्यात्। एवं दृष्ट्या अनुपलब्धिः। अत्र वदति सः नित्यत्वे यदा तु असौ नोपलभ्यते तदैतस्य सत्त्वेन किञ्चित् प्रमाणमस्ति। नित्यत्वे प्रमाणाभावात् अनुपलब्धिकाले नास्ति इति प्रतीयते। अनुपलब्धिः इदानीं शब्दस्य अनुपलब्धिः भवति इत्युक्ते शब्दविषयकज्ञानं नास्ति इत्यर्थः। शब्दस्य अनुपलब्धिः नाम तत् पासिटिव् इति भवति। शब्दस्य अनुपलब्धिः शब्दस्य उपलब्धिः नास्ति। उपलब्धिः नाम ज्ञानं। शब्दस्य अनुपलब्धिकाले इत्युक्ते तत्र शब्दाभावविषयकज्ञानम् इति वक्तव्यम्, अथवा शब्दविषयकज्ञानाभावः। अवगतं वा? शब्द अभावविषयकज्ञानम् इत्युक्ते ज्ञाने विषयः अभावः। अनुपलब्धि इति पक्षे तावत् शब्दविषयकज्ञानाभावः। अतः अनुपलब्धिकाले इत्युक्ते शब्दविषयकज्ञानाभावकाले किमिति अस्ति? नास्ति इति प्रतीयते। घटः नास्ति। ज्ञानाभावकाले घटः नास्ति इति ज्ञानं भवति। तत् पश्यतु, तत्र किं? नित्यत्वे प्रमाणाभावात्। किमर्थम् एवं? नित्यत्वे प्रमाणं नास्ति इति कारणात् शब्द अनुपलब्धिकाले किं न भवति? तत्र नास्ति इति प्रतीयते। तदनन्तरं न च नित्यस्यापि शब्दस्य आवरणेन आवृतत्वात् नोपलब्धिः इति वदति। पश्यतु, लोके पुरतः घटः विद्यते, तथापि किञ्चित् आवरणं विद्यते। एतादृश अनुभवः अस्माकं जीवने बहु अस्ति। तत्र बहुवारम् अन्विष्यापि कुत्र तत् सः पदार्थः गतः इति बहुवारम् अन्विष्य दुःखितः भवति। अन्ते तावत् वस्त्रस्य अधः अस्ति। एवं वा इति तस्य ज्ञाने जाते दुःखं गच्छति। एवञ्च तत्र किमर्थं प्रथमं बहुवारं दृष्टेपि अन्विष्टेपि किमर्थं पदार्थः न दृष्टिगोचरम् आगतः इति पृष्टे आवरणम् आसीत्। तद्वत् शब्दः मया न उपलब्धः। अनुपलब्धिं प्रमाणत्वेन आश्रित्य शब्दः अनित्यः इति कथनम् उचितं नास्ति। किञ्चित् तावत् यथा वा घटस्य उपरि यदि आवरणं स्यात् तदानीं घट अनुपलब्धिः एव भवति। अनुपलब्ध्या किं भवति? घट अभावविषयकज्ञानं भवति। पश्यतु, घटविषयकज्ञानाभावात् घटाभावविषयकज्ञानं भवति। अवगतं वा? एवं भवति किल। अतः आवरणमस्ति इति कारणात् नास्ति इति वक्तुं न शक्यते किल इति पृच्छति। नित्यस्यापि शब्दस्य आवरणेन आवृतत्वात् न उपलब्धिः।
वस्त्राद्यावृतरूपादिवत् इति न च वाच्यं वस्त्रादि आवृतरूपादिवत् रूपं वस्त्रेण आवृतम् इदानीं तावत् इदानीम् अस्य एतद् वीणारूपविषयकज्ञान अनुपलब्धिः मम भवति एतद् वीणारूपविषयकज्ञान अनुपलब्धिः विषयक अनुपलब्धिः अनुपलब्धिः इत्युक्ते ज्ञानाभावः एव किल रूपविषयक अनुपलब्धिः अनुपलब्धिः विद्यते इति कारणात् रूपं नास्ति इति वक्तुं शक्यते वा तत्तावत् आवृतं किल इति सः वदति तदानीं सः वदति सत्यम् इदानीं पश्यतु तत्र रूप अनुपलब्धिः मम अभूत् इत्यत्र किमर्थं रूप अनुपलब्धिः भवति इति पृष्टे वस्त्रेण आवृतं विद्यते रूपं तादृशसन्दर्भेषु आवरणज्ञानं भवति मम किमर्थं रूपं न पश्यसि वा पुरतः एव तिष्ठति किल वीणा इत्युक्ते सत्यं परन्तु सा वीणा वस्त्रेण आवृता इत्युक्ते आवरणज्ञानं मम भवति शब्दे त्वदुक्तरीत्या शब्दः नित्यः तदुपरि किञ्चित् आवरणं विद्यते अतः तावत् शब्दविषयक अनुपलब्धिः भवति इति यदि वदसि तदानीम् आवरणविषयकज्ञानं स्यात् किल किञ्चित् आवरणं विद्यते इति जानासि वा न अतः आवरणज्ञानमपि नास्ति शब्द अनुपलब्धिः अपि भवति शब्दः अन्यत्र अस्ति इत्यत्र प्रमाणं नास्ति अतः शब्दः अनित्यः इति वदतु वस्त्राद्यावृतरूपादिवत् इति वाच्यं रूपावरणवस्त्राद्युपलब्धेः इव शब्दावरण अनुपलब्धेः रूपस्य यत् आवरणं किं तत् वस्त्रादि तस्य उपलब्धेः इव तस्य यथा वा उपलब्धिः तद्वत् शब्द आवरण अनुपलब्धेः हेतोः पंचमी तत् कुत्र उक्तं सूत्रे सतः लिंगाभावात् सूत्रं किमस्ति सतः लिंगाभावात् इति अन्यत् सूत्रम् इति चैत्रो वक्ति मैत्रो वक्ति इति कुड्यादिना आवृतोपि चैत्रादिः वचनेन अनुमीयते तत्तद्वचनस्य भिन्नरूपत्वात् शब्दस्य नित्यत्वे तु तस्य ऐक्यात् भिन्नभिन्नवत् तनुम् अदे किम् अस्ति तत् भिन्नभिन्नवत् अनुमित्यनु ओ भिन्नभिन्नवद् अनुमित्यनुपपत्तिः तत् किम् भिन्नभिन्नवत् तत्र भिन्नभिन्नवत् भवतु इदानीं किञ्चित् वदति अन्यत् किञ्चित् वदति पश्यतु शब्दः नित्यः नास्ति इत्यत्र किञ्चित् प्रमाणं वदति शब्दः नास्ति इत्यत्र शब्दः अनित्यः एव एवं पश्यतु इदानीं कुड्यम् एकम् अस्ति कुड्यं नाम भित्तिः विद्यते किल भित्तिः एव कुड्यम् इति उच्यते इदानीं कुड्यम् इदानीम् अहम् अत्र तिष्ठामि मध्ये किञ्चित् कुड्यं विद्यते काचन भित्तिः विद्यते अन्यत्र तावत् एकत्र चैत्रः अन्यत्र मैत्रः इदानीं तावत् प्रथमं कश्चन गायति तदानीम् अहं वदामि इदं तावत् चैत्रस्य शब्दः चैत्रस्य गानम् इति तदनन्तरम् अन्यः गायति तच्छ्रुत्वा अहं तावत् इदं मैत्रस्य इदानीं पश्यतु कुड्येन यद्यपि आवृतः अहं कः आवृतः चैत्रोपि आवृतः मैत्रोपि आवृतः परन्तु शब्दः मम श्रुतिपथम् आगच्छति तत्र कः चैत्रः कः मैत्रः इति चैत्रस्य रूपं न पश्यामि परन्तु चैत्रं जानामि अहं पूर्वं चैत्रं जानामि मैत्रमपि जानामि इदानीं गानसमये इदं गानम् अयं शब्दः कस्य मुखात् आगतः इति न जानामि परन्तु अहं किं वदामि अयं ध्वनिः चैत्रस्य अयं ध्वनिः मैत्रस्य इति विविच्य वदामि यदि त्वदुक्तरीत्या शब्दः नित्यः नित्यशब्दे तावत् विकारः न भवति किल यः नित्यः पदार्थः नित्यपदार्थे विकारः न भवति यदि विकारः भवति इति अङ्गीकुर्मः तर्हि सः नित्यपदार्थः न भवति इदानीं शब्दः नित्यः इति वदसि किल यदि नित्यः शब्दः तर्हि तत्र विकारः नैव स्यात् यदि विकारः नैव स्यात्
तर्हि अयं शब्दः चैत्रस्य अयं शब्दः मैत्रस्य इति कथं वा वक्तुं शक्नोमि? भेदबुद्धिरेव न स्यात्। वस्तुतः तत्र भेदज्ञानं विद्यते। तस्मिन् शब्दे यदि आनुनासिक्यं विद्यते वा, मूकालपर्राण तर्हि चैत्रः एव, वायालपर्राण तर्हि मैत्रः एव। तर्हि आनुनासिक्यम् इति कस्य विकारः? शब्दे विकारः। निरनुनासिक्यम् इति शब्दे विद्यमानः विकारः। तर्हि विकारविशिष्टः अनित्यः एव इति वदति। सतो लिङ्गाभावात् इति चैत्रो वक्ति मैत्रो वक्ति इति कुड्यादिना आवृतोपि चैत्रादिः वचनेन अनुमीयते। वचनेन इत्युक्ते शब्दम् आधारीकृत्य ओ अयं चैत्रः एव इति तावत् एवं वदति, अनुमीयते। तत्तद्वचनस्य भिन्नरूपत्वात् चैत्रवचनं नाम शब्दः तद् भिन्नरूपः विद्यते, मैत्रवचनः शब्दः वचनं भिन्नरूपः विद्यते। शब्दस्य नित्यत्वे तु तस्य ऐक्यात् भिन्नभिन्नवत् अनुमितिः इत्यनुमित्यनु किमपि तत्र दोषः विद्यते। तत्र भिन्नभिन्नवद्विषये यथा वा अनुमितिः तथा अनुमितिः न उपलभ्यते, अनुमितिः न संगच्छते। किं कारणं? शब्दस्य नित्यत्वात्, एकरूपत्वात्। तदुक्तं कुत्र? नित्यवैधर्म्यात् इति एकं सूत्रम्। इदानीं सूत्रत्रयं गुणस्य सतोपवर्गः कर्मभिः साधर्म्यम् इति एकं सूत्रं, सतो लिङ्गाभावात् इत्यत्र इति द्वितीयं सूत्रं, नित्यवैधर्म्यात् इति। तदनन्तरं यत् इदानीम् अयं क्रमः समीचीनः। प्रथमं सूत्रस्य अर्थः वक्तव्यः, तदनन्तरं सूत्रं वक्तव्यम्। इदानीम् एवं रीत्या एव प्रतिपादितं विद्यते। भवतु। यत्तु नित्यशब्दः अनित्यत्वे द्वयोः गुरुशिष्ययोः अध्यापने अध्ययने च या प्रवृत्तिः तस्याः अभावप्रसङ्गात् आचार्यस्थः शब्दः यदन्तेवासिनम् आपद्यते तदध्यापनं यदि नित्यः शब्दः तदा विद्यमानस्य शिष्यस्य देशान्तरप्राप्तिः उत्पद्यते, अनित्यत्वे नास्य देशान्तरप्राप्तिः घटते इति वदति। शब्दः नित्यः, शब्दः नित्यः एव इति कश्चन वदति। अनित्यत्वे यदि शब्दः अनित्यः तदानीम् इतः परं यद् उच्यते वक्ष्यते तत्तावत् न संगच्छते. शब्दம் நித்தியமாக இருந்தால் நான் இப்போ சொல்கிறது ஒத்து வராது. शब्दம் अनित्यமாக இருந்தால் शब्दம் अनित्यமாக இருந்தால் நான் சொல்கிறது ஒத்து வராது. अनित्यत्वे किं भवति? द्वयोः गुरुशिष्ययोः, गुरुः अस्ति शिष्यः अस्ति, तयोः कुत्र प्रवृत्तिः? अध्ययने अध्यापने च प्रवृत्तिः। अध्ययने अध्यापने तर्हि एकमेव शब्दः एकः एव विद्यते। एकं शब्दम् आधारीकृत्य गुरुः अध्यापनं करोति, तमेव शब्दम् आधारीकृत्य शिष्यस्य अध्ययनमपि भवति। द्वयोः गुरुशिष्ययोः अध्यापने अध्ययने च या प्रवृत्तिः तस्याः अभावप्रसङ्गात्। यदि तावत् ननु गुरोः अध्यापनं विद्यते किल, तत् अन्यं शब्दम् आधारीकृत्य तत् अध्यापनं, शिष्यस्य अध्ययनं विद्यते किल, तत् अपि अन्यं शब्दम् आधारीकृत्य इत्युक्ते क्लेशः। परन्तु लोके तथा नास्ति। यदि तावत् गीतां पाठयति तर्हि गीता इति एकः शब्दः नित्यः स्यात्, तदानीमेव नित्यं गीतारूपं शब्दम् आश्रित्य गुरोः अध्यापनं शिष्यस्य अध्ययनम् इत्येतदुभयं संगच्छते। उपरि वदामः, यत्तु नित्यः शब्दः यत्तु नित्यः शब्दः, यत्तु इति त्यजतु, नित्यः शब्दः अनित्यत्वे द्वयोः गुरुशिष्ययोः अध्यापने अध्ययने च या प्रवृत्तिः तस्याः प्रवृत्तेः अभावप्रसङ्गात्। कथम्? आचार्यस्थः शब्दः यदन्तेवासिनम् आपद्यते तदध्यापनम्। अवगतं वा? अध्यापनं नाम किम्? आचार्ये यः शब्दः विद्यते सः शब्दः तत्र अन्तेवासिनं प्रति गच्छति। तर्हि शब्दः नित्यः इति अङ्गीकृते एव
आचार्ये विद्यमानः शब्दः स एव शब्दः शिष्यं प्रति गच्छति इत्युक्ते अध्ययनम् अध्यापनम् इति वक्तुं शक्नुमः। सः अन्यः शब्दः, सः तावत् अन्यं शब्दं प्रतिपद्यते इत्युक्ते நான் ஒன்று சொல்லி தருவேன், நீ ஒன்று புரிஞ்சுக்கணுன்ற மாதிரி ஆகிடும். आचार्यस्थः शब्दः यद् अन्तेवासिनम् आपद्यते तत् अध्यापनं. यदि नित्यः शब्दः तदा विद्यमानस्य शिष्यस्य देशान्तरप्राप्तिः विद्यमानस्य शब्दस्य शिष्यस्य इति असाधु विद्यतेडा. இதெல்லாம் தான் நான் சொன்னேன், புரியுதா? நானே நேற்று பாருங்க சிஷ்யன்ஸேன்னு இருக்கா, என்னடா சிஷ்யம் எங்கடா போகிறான்னு நினச்சேன். இப்போ शब्दः नित्यः इति अङ्गीकृते एव किं भवति, गुरौ विद्यमानः शब्दः ट्रावल् कृत्वा शिष्यं प्रति गच्छति. तदानीं तदा एव विद्यमानस्य शब्दस्य देशान्तरप्राप्तिः उपपद्यते. अनित्यत्वे यदि शब्दः अनित्यः, गुरौ विद्यमानः शब्दः नष्टः, अनित्यः नष्टः स्यात्. वीचितरङ्गन्यायस्य तत्र नाङ्गीकारः. वीचितरङ्गन्यायः कस्य इत्युक्ते शब्दनित्यत्वपक्षे एव. अवगतं वा? नित्यः शब्दः किं भवति, तावत् किञ्चित् तावत् लयं गच्छति, विनाशः इति मास्तु, पुनः स्वसदृशम् अन्यं शब्दं सः उत्पादयति. एवं वीचितरङ्गन्यायः अङ्गीक्रियते. तत्र नाशः इति नाङ्गीक्रियते. भवतु प्रथमः शब्दः नष्टः, द्वितीयं शब्दं नूतनम् उत्पादयति इति तादृशरीतिः नास्ति. अवगतं वा? एवञ्च अस्य देशान्तरप्राप्तिः कदा उत्पद्यते, कदा उपपद्यते इत्युक्ते नित्यत्वपक्षे. शब्दस्य देशान्तरप्राप्तिः उत्पद्यते इत्युक्ते उपपद्यते. अनित्यत्वे नास्य देशान्तरप्राप्तिः घटते. अवगतम्? आचार्यमुखात् यदा उत्पन्नः तदानीं नष्टः. कथं वा अयं शिष्यस्य श्रुतिपथं गन्तुं शक्नोति? अनित्यत्वात्. किञ्च अध्यापनं नाम शिष्येभ्यः शब्दस्य दानं. पुनः वदति अध्यापनं नाम किम्? अध्यापनं नाम विशिष्य वेदविषये एव. तत्र वेदाध्ययनम् इत्युक्ते शब्दग्रहणमेव वेदाध्ययनं. शब्दग्रहणमेव तत्र गीतां पाठयति इत्युक्ते अर्थं वदति, गीताम् अध्यापयति इत्युक्ते शब्दमेव तथैव वदति इत्यर्थः, वदति अनुवदति इत्यर्थः. अध्यापनं नाम किं? शिष्येभ्यः शब्दस्य दानं. शब्दस्य दानम् इत्युक्ते यदि शब्दः अनित्यः तर्हि दातुं न शक्नोति किल. शिष्येभ्यः शब्दस्य दानं. सः यदा स्थिरः भवेत् तदा तस्य दानं सम्भवेत्. संभवेत् इति अस्ति. किञ्च दीयमानं वस्तु दातृ प्रतिगृहीत्रोः अन्तराले तिष्ठति. तत्सर्वं विस्तरेण वदति. इदानीं दानं कदा भवति इत्युक्ते यः दाता यः प्रतिगृहीता उभयोः मध्ये दीयमानं वस्तु तावत् तिष्ठेत्, तदानीमेव दानं भवति. कथम् इत्युक्ते एकम् उदाहरति. देवदत्तः गां विप्राय ददाति. देवदत्तः दाता, विप्रः तावत् प्रतिगृहीता. दीयमानं वस्तु तावत् गौः. इदानीं दातुः देवदत्तस्य प्रतिगृहीतुः विप्रस्य च मध्ये गौः तिष्ठति. तद्वत् अध्यापकः शब्दं ददाति, वेदं ददाति इत्युक्ते वेदरूपशब्दः तावत् नित्यः स्यात्, मध्ये तिष्ठेति इति वदति. किञ्च दीयमानं वस्तु दातृ प्रतिगृहीत्रोः अन्तराले तिष्ठति. गौरीवायं शब्दोऽपि तादृशः, अन्तरालस्थेनापि श्रवणात्. अवगतं वा? किञ्च यः अन्तराले विद्यते, किमर्थम् इत्युक्ते इदानीं ददाति, प्रतिगृह्णाति, मध्ये गौः तिष्ठति, कश्चन तावत् मार्गे गच्छति, सोऽपि गां द्रष्टुं शक्नोति. एवञ्च दीयमानं वस्तु अन्यः अपि कश्चन द्रष्टुं शक्नुयात्. तर्हि एवमेव किल, वेदं यदि अध्यापयति, कश्चन यदि गच्छेत् सोऽपि शृणुयात्, तर्हि सः नित्यः एव, गौरिव सः नित्यः एव किल इति वदति. गौरीवायं शब्दोऽपि तादृशः, अन्तरालस्थेनापि श्रवणात्.
अनित्यस्य मध्ये स्थितिः न स्यात्, अनित्यत्वे सति मध्ये स्थितिः न स्यात्। किञ्च अभ्यासादपि शब्दस्य नित्यता, यथा पञ्चकृत्वः रूपं पश्यति, स्थिरस्य रूपस्य अभ्यासः दृष्टः, तथा दशकृत्वः इदानीं किम् इदानीं किमर्थम् इदानीं नित्यत्वसाधकमेव किल एतत् सर्वम्। यत्तु इति आरब्धं वा, तदेव यत्तु नित्यः शब्दः सद्यः। इदानीं कीदृशी कीदृशी युक्तिः इत्युक्ते शब्दस्य नित्यत्वसाधनयुक्तिः एतत् सर्वम् अवगतं कुदा न इङ्गेயும் வேற எங்கேயும் போயில்லையா, நானும் மாற்றி சொல்லலையா, विस्मृति वन्दते। शब्दः नित्यः इत्यत्र अन्यदपि प्रमाणं विद्यते इति वदति। अभ्यासात् इदानीं शब्दस्य अभ्यासं करोति, शब्दस्य अभ्यासं वेदं तावत् अधीते कश्चन 10 वारं वदति, प्रतिदिनं 10 वारं वदति, 10 दिनानि वदति, तदेव किमित्युच्यते अभ्यासः, आवृत्तिः इति तिरुवै इति उच्यते। तत्र अभ्यासादपि अभ्यासरूप हेतोः अपि शब्दस्य नित्यत्वं भवति। कथं? यथा पञ्चकृत्वः रूपं पश्यति, स्थिरस्य रूपस्य अभ्यासः दृष्टः। इदानीं पश्यतु, तत् सिनेमां दृष्टवान् वा, चलच्चित्रं दृष्टवान् वा इति पृच्छति। 5 वारं दृष्टवान् इति। 5 वारं कदा वा अयं द्रष्टुं शक्नोति? तदेव सिनेमा यदि नित्यं स्यात्, चलच्चित्रं यदि नित्यं स्यात्, तदानीमेव द्रष्टुं शक्नोति। एकवारं दृष्टवान्, तद्गतं, द्वितीयवारं दृष्टवान् इत्युक्ते अन्यदेव सः द्रष्टुं शक्नोति। यदि समानमेव चलच्चित्रं, समानमेव रूपं 5 वारं दृष्टवान् इति कश्चन वदेत्, वक्तुं शक्नुयात्, तर्हि किं ज्ञायते? तत् रूपं, तत् चलच्चित्रं नित्यं नाम अस्माकं रीत्या तत् इदानीं प्रचलति इत्यर्थ, एङ्गो ओडिन् इरुक्कुन्नु अर्थं, एडुत्तुट्टाना पार्क्क मुडियादे। तर्हि तद् पञ्चकृत्वः पश्यति इत्यत्र रूपं तदेव रूपं पुनः अभ्यस्तं भवति। உன் கண்ணில் அதுவே திருப்பி படுறது, நீ அதை பார்த்தேன்னு அப்படி சொல்ல, உன் கண்ணில் அது 5 வாரம் பட்டுதுன்னு அர்த்தம். உன் கண்ணில் அந்த படம் 5 தடவை பட்டுது அப்படின்னா சப்தம் நித்தியம் தானே, ரூபம் நித்தியம் சொல்கிறோம் இல்லையா, அதே மாதிரி தானேன்றாரு. யதா பஞ்சகிருத்வः ரூபம் பஷ்யதி, ஸ்திரஸ்ய ரூபஸ்ய அபியாசः दृष्टः। पश्यतु, दर्शनक्रियायाः अभ्यासः इति न उक्तं, रूपस्य अभ्यासः इति उक्तं। இதெல்லாம் சாஸ்திரக்காரர்கள் பண்ணுவோம், அந்த இடத்துக்கு நம்ம டக்குன்னு மாற்றிடுவா। रूपस्य अभ्यासः दृष्टः, तथा दशकृत्वः अधीतः अनुवाकः, अनुवाकं तावत् 10 वारम् अधीतवान् इति अभ्यासः भवति इत्युक्ते कः तत्र नित्यः? शब्दस्य स्थैर्ये प्रमाणं, स्थैर्यं नाम नित्यत्वे तदेव प्रमाणं। यदि शब्दः अनित्यः तर्हि एकमेव अनुवाकम्, अमुम् अनुवाकं 10 वारम् अधीतवान्, अमुमेव अनुवाकं वा? आं सर्, तर्हि अयम् अनुवाकः नित्यः। स्थैर्ये प्रमाणं। पश्यति स्थिरस्य एकस्यैव 10 वाराध्ययने हि तथा व्यवहारः इत्युक्ते मया तत्र किमस्ति पूर्वत्र दशकृत्वः अनुवाकः अधीतः, दशकृत्वः अनुवाकः अधीतः इति अयं व्यवहारः कदा भवति इत्युक्ते प्रथमदिने यः शब्दः सः अन्यः, द्वितीयदिने यः शब्दः सः अन्यः इत्युक्ते दशकृत्वः अनुवाकः अधीतः इति प्रयोगः न भवति। अयं प्रयोगः कदा भवति? एकस्यैव शब्दस्य पुनः यदा अभ्यासः, तदानीमेव दशकृत्वः अनुवाकः अधीतः इति प्रयोगः भवति। एकस्यैव 10 वाराध्ययने हि तथा व्यवहारः भवति। तस्मात् सिद्धे च स्थैर्ये विनाशक अनुपलब्धेः तावत्कालं स्थिरं चैनं कः पश्चान्नाशयित्येति इति न्यायात् नित्यत्वम्। पश्यतु, सिद्धे च स्थैर्ये विनाशक अनुपलब्धेः नित्यत्वम्। इदानीं भवतु एवम् अङ्गीकुर्मः। कथम् इत्युक्ते
यदा दशवारम् अयम् अधीते दशवारम् अधीते किल दशवारं यानि अध्ययनानि तादृश अध्ययनकालेषु सः अनुवाकः नित्यः आसीत् ततः परं नष्टः इति वक्तुं शक्यते किल इति कश्चन पृच्छति तदानीं वदति भवतु इदानीं तस्य उत्तरम् अहं वदामि तर्हि दशवारं सः अधीते इत्युक्ते तावत् कालम् अयं शब्दः तिष्ठति इत्युक्ते शब्दस्य किञ्चित् कालपर्यन्तं स्थैर्यं त्वया अङ्गीकृतं किल इतः पूर्वं तावत् शब्दः अनित्यः इत्युक्ते क्षणिकः एकस्मिन् क्षणे एव नश्यति इति इदानीं किञ्चित् तावत् किं वदामः डेवलप्मेण्ट् विद्यते किञ्चित् कालपर्यन्तं तिष्ठति स्थैर्यं जातं किल तर्हि तत्र मम वादः यदि दशवारम् अध्ययनं यावत्पर्यन्तं करोति तावत्पर्यन्तं यदि सः शब्दः स्थातुं प्रभवति तर्हि शतवारम् अध्ययनं क्रियतां तावत्पर्यन्तं तिष्ठतु दशवारपर्यन्तमेव स्थातुं शक्नोति ततः परं तावत् अयं वृद्धः भवति इति प्रमाणमस्ति वा अतः शब्दः नित्यः एव अङ्गीक्रियताम् अवगतं वा तस्य किं तदर्थम् एकं कश्चन न्यायः तावत्कालं स्थिरं चयनं कः पश्चान् नाशयिष्यति तावत्कालं स्थिरम् इत्युक्ते दशवार अध्ययनपर्यन्तं स्थिरः विद्यते अयं शब्दः तावत्कालं स्थिरं च येनं पश्चात् दशवारम् अधीतं वा तर्हि लाकप् करोतु इदानीम् इति कः नाशयिष्यति इति न्यायात् नित्यत्वम् इति केचन वदन्ति यत्तु इति आरब्धं किल एतत् पर्यन्तम् एतत् सर्वं न इति निराकरोति अनित्यत्वे नानात्वेपि अध्ययनस्य अभ्यसनस्य प्रतिभिज्ञानस्य च दृष्टत्वात् अनन्तरं पश्यामः वा श्रीगुरुभ्यो नमः